नमस्कार मित्राणि शुभसन्ध्या। पूर्वमेव गतदिने वयं क्लासिकल संस्कृत टीचर पुनश्च इत्युक्ते सीटेट् निमित्तं भवतु अथवा सीएसटी निमित्तं भवतु ये खलु सिद्धतां कुर्वन्ति तेषां कृते एकं वयं संस्कृत पेडागोजि सम्पर्के एव एकं स्वतन्त्र वीडियोम् आनीतवन्तः आसन्। अद्य पुनः वयं तस्यैव द्वितीयभागे इतोपि 20 प्रश्नान् एव अत्र चर्चां कुर्मः। महत्त्वपूर्णप्रश्नाः सन्ति इति वक्तुं शक्नुमः एव, यतोहि एतस्मात् सन्दर्भात् परीक्षासु ये प्रश्नाः आगच्छन्ति। यदि नूतनाः सन्ति भवन्तः संस्कृत मीडियं मध्ये तैः तत् टेलिग्राम् द्वारा भवन्तः फलो कर्तुम् अर्हन्ति। नियुक्तिसम्पर्कीय प्रत्येकसूचना भवन्तः इतः प्राप्स्यन्ति। PDF इत्यादिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविष्टुम् अर्हन्ति। PDF आदिकं टेलिग्राम् तु प्राप्स्यन्ते एव। आरम्भं कुर्मः एव सत्रं। प्रथमप्रश्नः अस्ति, प्राथमिकस्तरस्य मूल्याङ्कनाय अधोलिखितेषु कथनेषु किं सम्यक् अस्ति? अत्र प्रश्नम् अथवा समीचीनम् अस्ति। मूल्याङ्कनं कर्तुम् अधोलिखितेषु किं सर्वाधिक उत्तमम् अस्ति? मूल्याङ्कनसम्पर्के प्रश्नः अस्ति। मूल्याङ्कनं प्रति सत्रान्ते भवितव्यम्, एतत्तु न भवति। प्रतिसत्रे इत्युक्ते एकमासात्मकसत्रः भवितुम् अर्हति। इत्युक्ते सेमिस्टर् वैस् मूल्याङ्कनं कर्तुं शक्नुमः प्राथमिकछात्राणां न उत्तमं नास्ति एव। परवर्ती विकल्पः अस्ति, मूल्याङ्कनं राज्य आधारितप्रक्रिया भवेत्, सर्वथा राज्येन एव आयोजनीयं। राज्य आधारेण भविष्यति, तत्र राज्यस्य एव हस्तक्षेपः भविष्यति। एतत् काचित् पात्रता परीक्षा अस्ति चेत् तत्र राज्य आधारेण भवति, किन्तु प्राथमिकशिशूनां कृते अस्ति, अतः राज्य आधारिता अपि न भविष्यति। मूल्याङ्कनं विद्यालय आधारितं भवेत्, अध्ययनम् अध्यापनं च अन्तःग्रथितप्रक्रिया अस्ति। एतद् किं भवेत्, विद्यालये एव व्यवस्था भवति, यतोहि मूल्याङ्कनम् अध्ययनम् अध्यापनस्य कश्चन अंशः अस्ति एव। अध्ययनं भवति, अध्यापनं भवति, एतयोः अंशः भवति मूल्याङ्कनं। मूल्याङ्कनं सर्वेषां भवति, छात्राणां भवति, शिक्षकाणाम् अपि मूल्याङ्कनं भवति, अतः विद्यालय आधारितः भवेत्, तेन एव सर्वेषां लाभः भवति एव। मूल्याङ्कनं प्रतिवर्षं केवलम् एकवारम् आयोजनं न, एतदपि सम्यक् नास्ति। अतः सम्यक् विकल्पं किम् अस्ति अत्र पश्यामः चेत् तृतीयविकल्पः एव सम्यक् भवति। परवर्ती प्रश्नं प्रति गच्छामः। संवादविधौ इदं भवति। संवादविधौ एतद् एकवारम् अवगच्छन्तु एव, किम् अस्ति संवादविधौ इदं भवति। शिक्षकः रोचकतया कथां श्रावयति। पुनश्च अस्ति चित्र आधारित प्रश्नोत्तरमाध्यमेन कथां निष्कासयति। चित्र आधारितः अस्ति चेत् संवादः कुत्र भवति? संवाद इति प्रश्नस्य अर्थमेव एकवारम् अवगच्छन्तु। संवाद इत्युक्ते वार्तालापस्य आदानप्रदानम्। एकः वदति चेत् अपरः अपि वदति, अथवा शिक्षकः वदति छात्रः न वदति। प्रथमे विकल्पे पश्यन्तु, केवलं शिक्षकः रोचककथां वदति, अत्र छात्रस्य क्रियाकार्यं नास्ति। द्वितीयप्रश्ने चित्रमाध्यमेन एव कथा निष्कासनं भवति, अत्र शिक्षकस्य कार्यं नास्ति, अतः अधिकशिक्षकस्य कार्यं न प्रचलति, संवादः न भवति। तृतीयं पश्यन्तु, शिक्षकस्य सहयोगेन छात्राः पात्रानुसारं कथां पूर्णं कुर्वन्ति। शिक्षकः तत्र सहायतां करोति, तेन एव छात्राः किं कुर्वन्ति, कथं प्रस्तुतं कुर्वन्ति। अतः सम्यक् विकल्पः अत्र भवति। पश्यामः चेत् तृतीयविकल्पः एव सम्यक् विकल्पः, अत्र तृतीयविकल्पः भवति। चतुर्थः तु नास्ति एव, यतोहि तृतीयविकल्पः भवति। परवर्ती अस्ति, दृश्यकाव्यस्य श्रव्यकाव्यस्य उदाहरणं किम्? दृश्यश्रव्यकाव्यस्य उदाहरणं किम् अस्ति? व्याकरणं, कथा, काव्यं, रूपकम्। अत्र भ्रमवशात् एव रूपकस्थाने स्थपकम् इति अभवत् एव, रु एव अत्र भवति, रूपकम्। अत्र एतद् स्क्रीन् मध्ये सम्यक्तया लेखनकार्यं न भवति, स्क्रीन् किञ्चित् समस्यायुक्तमस्ति। रूपकम् इत्युक्ते नाटकं भवति। दृश्यं भवति, श्रव्यं भवति, एतत् कार्यद्वयं प्रचलति। कुत्र इत्युक्ते रूपके नाटके भवति। नाटके वयं नाटकं द्रष्टुं शक्नुमः, नाटके वयं नाटकं श्रोतुं शक्नुमः। अतः सम्यक् किं विकल्पः भवति? प्रथमत्रयविकल्पः तु न भवति एव, सम्यक् विकल्पः चतुर्थः एव अस्ति, रूपकम् इति। व्याकरणं केवलम् एतद् श्रवणं भवति, दर्शनमेव पुस्तकं भवति चेत् कथा अपि नास्ति, सम्यक् अस्ति रूपकम् इति। परवर्ती प्रश्नं पश्यन्तु, नाटकशिक्षणस्य इदं महत्त्वम् अस्ति। नाटकशिक्षणस्य किं महत्त्वम् अस्ति इति प्रश्नं करोति। अभिनय, वस्तु, मूर्ति, सङ्गीतादिकलानां विकासः। इत्युक्ते अभिनय, वस्तु, मूर्ति, सङ्गीत इत्यादीनां कलानां विकासः अत्र अस्ति मुख्यं वा? शारीरिक, मानसिक, सामाजिक, चारित्र्यनैतिकविकासः एतदस्ति वा? शारीरिक, मानसिक, चारित्रिकविकासः इत्यादि आवश्यकमस्ति वा? एतदस्ति वा? घटनायाः अवगमनं सरलतया भवति, अथवा सर्वे अपि। अत्र सम्यक् विकल्पः यदि पश्यन्ति चेत् सर्वे अपि इति शुद्धं भवति एव, यतोहि
नाटकशिक्षणं यदा दद्मः तदा अभिनय वस्तु मूर्ति इत्यादि कलानां विकासः भवति, अत्र संशयः नास्ति। शारीरिक मानसिक सामाजिक चरित्राणामपि विकासः भवति, घटनायाः अवगमनमपि सरलतया भवति, अतः सम्यक् विकल्पः अत्र भवति सर्वे अपि इति। परवर्ती प्रश्नं प्रति गच्छामः। व्याकरणगतकार्याणि कानि कानि सन्ति एव? सन्दर्भ अनुसाराणि भवेयुः, जीवनानुकूलानि भवेयुः, पूर्णतया रूपानुसाराणि भवेयुः, स्मृतिकेन्द्रितानि भवेयुः। अतः पश्यन्तु, व्याकरणं सर्वदा कीदृशं भवेत्, व्याकरणस्य अथवा व्याकरणकार्याणि कीदृशानि भवेत्, अस्माकं सन्दर्भ अनुसाराणि भवेत् एव। यत् विषयः अस्ति, यत् प्रसङ्गः अस्ति, स प्रसङ्गानुसारं सन्दर्भ अनुगुणम् एव भवेयुः। जीवन अनुकूलानि, व्याकरणं पठामः अस्माकं जीवनस्य आवश्यकता अनुसारम्, एतद् न सम्यक् अस्ति। पूर्णतया रूपानुसाराणि भवेयुः, रूपानुसारं भवत्, एतदपि अशुद्धम् अस्ति। स्मृतिकेन्द्रितानि, एतदपि अशुद्धम् अस्ति। सम्यक् अस्ति अत्र सन्दर्भ अनुगुणमेव, यद् विकल्पः अस्ति अथवा यः विषयः अस्ति तद् विषयानुगुणं भवेत् एव। सन्दर्भ अनुगुणमेव सर्वदा व्याकरणगतकार्याणि प्रचलते एव। परवर्ती प्रश्नं प्रति गच्छामः। पदच्छेदः, पदार्थ उक्तिविग्रह, वाक्ययोजना, आक्षेप अर्थ समाधान व्याख्यानं षड्विधं स्मृतं। श्लोके अस्मिन् किं विधिं प्रति संकेतं कृतः? पदच्छेद, परवर्ती समये पदार्थ उक्ति विग्रह, वाक्ययोजना, आक्षेप अर्थ समाधानम् इत्यादि षड्विधानि कार्याणि श्लोके कस्य उत्तरं प्रदानं करोति अथवा कस्य विधेः नाम अस्ति एव। पदच्छेद करोति, पुनश्च पदानाम् अर्थं निष्कासयति, विग्रहवाक्यं करोति, तत्र कष्टशब्दानाम् अर्थं वाक्ययोजनां करोति। एतत् सर्वं कुत्र भवति इत्युक्ते व्याख्यानविधिमध्ये भवति। प्रश्नोत्तरीति दण्डान्वयविधिः अस्ति, अत्र न प्रचलति एव। सूत्रविधिमध्ये अपि न आगच्छति, व्याकरणविधिमध्ये अपि एतत् सर्वं न आगच्छति। व्याख्या यदा वयं कुर्मः तस्मिन् समये एव पदानां पदच्छेदः करणीयः, पुनश्च पदार्थ उक्तिविग्रहः अपि करणीयः, वाक्ययोजना अपि तत्र आगच्छति। अतः सम्यक् विकल्पः अत्र प्रथमविकल्पे भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। अस्मिन् नाटकशिक्षणविधौ स्वयमेव सर्वेषां नाटकपात्राणां वाचिकम् अभिनयं करोति। प्रश्नमस्ति, अस्मिन् नाटकशिक्षणविधौ स्वयमेव सर्वेषां नाटकपात्राणां वाचिकम् अभिनयं करोति। यदा नाटकशिक्षां वयं दद्मः तस्मिन् समये किं भवति, न एकः भवति यः किं करोति, स्वयमेव सर्वेषां नाटकपात्राणां वाचनं कृत्वा, एकः नाटकः अस्ति रामायणसम्पर्के, सः एव रामः भवति, सः एव लक्ष्मणः भवति, सः एव हनुमान् भवति। एवं प्रकारेण यद् नाटकं करोति तद् किम् अस्ति, यः करोति तत् किम् अस्ति, नाट्यविधौ व्याख्याविधि, अभिनयविधि, कक्षाभिनयविधि। व्याख्याविधिः तु न भविष्यति, एतत्तु भवन्तः जानन्ति एव, अत्र संशयः न भवेत् एव। अभिनयविधिः इत्युक्ते नाटकविधिः, किन्तु यस्मिन् नाटके एकः एव सर्वं कार्यं करोति तद्भवति आदर्शनाट्यविधिः इति। आदर्शनाट्यविधिमध्ये किं भवति, यः आदर्शपात्रः अस्ति, यथा चलचित्रमध्ये यः सीनियर् एक्टर् भवति सः एव किञ्चित् अभिनयं कृत्वा दर्शयति। अतः सम्यक् विकल्पः अत्र किम् अस्ति, आदर्शनाट्यविधिः इति। परवर्ती प्रश्नं प्रति गच्छामः। अनुवादशिक्षणस्य किं प्रयोजनं? मूलभाषा अनुदितभाषयोः ज्ञानं भव। एतत् सम्यक् अस्ति एव। यदि अनुवादं पाठयामः चेत् एतत् मूलभाषा पुनश्च भाषाद्वयस्य ज्ञानं तु आवश्यकमेव, अत्र संशयः नास्ति। छात्राणां व्याकरणज्ञानं पृष्ठं भवति, एतदपि अस्ति अस्माकं व्याकरणसम्पर्कीय ज्ञानमपि किञ्चित् अवगच्छतु इति। शब्दकोशस्य बुद्धिः भवति, एतदपि अनुवादशिक्षणस्य अपि एकम् अंशः अस्ति एव। अतः सम्यक् विकल्पः अस्ति सर्वमपि इति। अनुवादः भवति, भाषाद्वयम् अत्र कार्यं करोति। प्रथमः अस्ति संस्कृततः ओडियां प्रति गच्छति, अनेन किं भवति, मूलभाषा अस्ति संस्कृतभाषायाः ज्ञानम् आगच्छति, ओडियाभाषायाः ज्ञानम् आगच्छति। पुनः अनुवादं कुर्मः चेत् तस्मिन् स्थाने अपि व्याकरणस्य अपि सामान्य आवश्यकता भवेत् एव, अन्यत् तत्रापि अशुद्धताम् आगच्छति। शब्दकोशस्य बुद्धिः, यदि उभयोः भाषयोः यदि शब्दकोशस्य ज्ञानं न भवति चेत् तत्रापि समस्या भवति, अनुवादं कर्तुं न शक्नोति। अतः चतुर्थविकल्पः सर्वमपि एव शुद्धं भवति। परवर्ती प्रश्नः अस्ति, प्रत्यक्षविधेः अपरनाम किम्? प्रत्यक्षविधेः अन्यनाम किम् अस्ति इति प्रश्नं करोति एव। निर्वाधविधिः, वार्तालापविधिः, संयुक्तविधिः, पाठ्यपुस्तकविधिः इति। पश्यामः चेत् तत्र सम्यक् उत्तरं भवति, निर्वाधविधिः एव प्रत्यक्षविधेः एव अपरनाम अस्ति एव। निर्बाधविधिः निः अबाध भवति,
निर्वादविधिः एव पत्तगिविधिः अन्यनाम अस्ति। वार्तालापविधिः नास्ति, संयुक्त अपि न भवति, पाठ्यपुस्तकविधिः अपि न भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। सप्तमी कक्षायाः अध्यापिका पाठ्यव्याकरणनियमान् अधिकृत्य विद्यार्थीनां ध्यानम् आकर्षयति। वास्तविकजीवनस्य परिस्थितिभ्यः गृहीत्वा बहूनि उदाहरणानि ददाति। तदा सा समूहेषु छात्रे विवेचनं कारयति, व्याकरणनियमान् च अन्वेष्टुं प्रेरयति। इदं किं कथ्यते? प्रकरण अनुसारि व्याकरणं, पाठ्य अनुसारि व्याकरणं, छात्र अनुसारि व्याकरणं, अनुवादानुसारि व्याकरणम्। अत्र पश्यामः चेत् समीचीनविकल्पः किं भवति नाम प्रश्नम् एकवारम् अवगच्छन्तु। अध्यापिका अस्ति, सप्तमी कक्षा छात्रान् पाठयति, व्याकरणनियमम् अधिकृत्य विद्यार्थिनां ध्यानम् आकर्षणं करोति, वास्तविकजीवनस्य परिस्थितिभ्यः गृहीत्वा उदाहरणानि ददाति। तस्य लक्ष्यम् अत्र किम् अस्ति? पाठ्यपुस्तक आधारित, यथा विद्यालये अहं यदा पाठयन् आसं तस्मिन् समये लट् लकार इति एकः बिन्दुः आगच्छति, तदा आधारीकृत्य एका कथा भवति। तस्मिन् समये अहं किं करोमि, छात्राणां कृते अहमेकं कथां वदामि, तद् भवन्तः लिखन्तु, अथवा तद् आधारीकृत्य प्रकल्पकार्यमपि लट् लकारसम्बन्धीय एकं कथां लिखन्तु। कथा वर्तमान स्वस्य जीवनसम्पर्के भवतु। पाठ्यपुस्तक अनुसार व्याकरणमेव, पाठ्यपुस्तके यथा व्याकरणनियमाः सन्ति तद् आधारीकृत्य एव तद् लेखनाय एव अध्यापिका आदेशं ददाति। तस्य लक्ष्यं किम् अस्ति? वास्तविकजीवनस्य परिस्थितिभ्यः गृहीत्वा बहूनि उदाहरणानि ददाति एव। तस्य लक्ष्यम् अस्ति पाठ्यपुस्तके यः व्याकरणबिन्दुः अस्ति तद् आधारीकृत्य सः कथञ्चित् लिखेत् एव। परवर्ती प्रश्नं प्रति गच्छामः। संस्कृतशिक्षणे प्रत्यक्षविधेः प्रयोगः कः कृतवान्? कः आरम्भः करोति एव? प्रोफेसर् वी.पी. वकील् महोदयः, लिण्डेस् महोदय, हर्बर्ट् महोदय, वेस्ट् महोदय। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। प्रत्यक्षविधेः एव आरम्भं भवति जर्मनी प्रदेशे, तस्य आरम्भं करोति प्रोफेसर् वी.पी. वकील् महोदय एव प्रारम्भिकसमये। तद्वदेव कदाचित् प्रश्नः भवितुम् अर्हति, व्याकरण अनुवादविधि भण्डारकरविधेः आरम्भं कः करोति? भारते प्रोफेसर् गोपालकृष्ण भण्डारकरः एव। परवर्ती प्रश्नं प्रति गच्छामः। प्राथमिकस्तरः पठनसामर्थ्यस्य मूल्याङ्कनाय अधस्तनेषु किम् उपयुक्तं? नाम प्राथमिकस्तरपाठनार्थम् अथवा मूल्याङ्कनार्थम् अधस्तनेषु किम् उपयुक्तम् अस्ति एव? वर्णमाला अभिज्ञानं, विरामादि चिह्नानां ज्ञानं, पाठन अवबोध, पठनधारा प्रवाहिता। प्राथमिकछात्राः सन्ति, अतः तेषां कृते मुख्यं किम् अस्ति? पठनधारा प्रवाहिता। अवबोधनं छात्राः कियत् अवगतवन्तः तद् अस्माकं न ज्ञातव्यं। छात्राणां विषयज्ञानं कियत् अस्ति एतद् अस्माकं न ज्ञातव्यम्, अतः तृतीयविकल्पः न भवति। ते सम्यक् रूपेण पुस्तकं पठन्तु इति अस्माकं लक्ष्यं भवेत्। वर्णमालाविषये अनन्तरं चिन्तनीयं, विरामादिविषये तु सर्वान्ते एव चिन्तनीयं। यदि क्रमानुसारं पश्यामः, पठनधारा प्रवाहिता प्रथमे, द्वितीये भवति वर्णमाला अभिज्ञानं, तृतीये पश्यामः चेत् विरामादिचिह्नानां ज्ञानं, विरामादिचिह्नः चतुर्थे भवितुम् अर्हति, तृतीये एव पाठस्य अवबोधः इति भवितुम् अर्हति एव। परवर्ती प्रश्नं पश्यन्तु। अधोलिखितेषु व्याकरण अनुवादविधिः किं न करोति? व्याकरण अनुवादविधि मध्ये कः कार्यं न करोति? मातृभाषाशिक्षण उत्साहवर्धनं सम्यक् अस्ति एव। ट्रान्स्लेशन् मेथड् अस्ति, यत् वयं विद्यालयशिक्षामध्ये कुर्मः एव। संस्कृतस्य एकं पङ्क्तिं पठामः, अनन्तरं तस्य ओडिया अनुवादं कुर्मः। मातृभाषाद्वारा शिक्षणस्य उत्साहवर्धनं भवति, व्याकरणाय महत्त्वप्रदानं भवति, सामान्यव्याकरणज्ञानमपि प्राप्तं भवति, अत्रापि संशयः नास्ति। छात्राणां संवादकौशलस्य वर्धनं, संस्कृतं पाठयामः, ओडिया भाषाद्वारा बोधयामः, अनेन किं छात्राणां संवादकौशलस्य वर्धनं भवति वा न? छात्राणां धाराप्रवाहेन भाषाप्रयोगे सामर्थ्यकरणम् एतदपि न भवितुम् अर्हति। धाराप्रवाहरूपेण छात्रः भाषाप्रयोगं कर्तुमपि सामर्थ्यमपि न प्रदानं करोति। अतः किं सम्यक् अस्ति चेत् पश्यामः, प्रथमद्वितीयविकल्पः तु एव अनुवादविधेः एव समर्थनं करोति, किन्तु तृतीयचतुर्थं न करोति। अतः सम्यक् विकल्पद्वयं भवितुम् अर्हति। तथापि यदि पश्यामः चेत् सर्वोत्तमं किम् अस्ति? तृतीयविकल्पः अस्ति। छात्राणां संवादकौशलस्य वृद्धिः भवितुं न अर्हति। धाराप्रवाहरूपेण कदाचित् पठनकौशलस्य अथवा सः पुस्तकपठनस्य अधिकं भवितुम् अर्हति, पुस्तकपठनस्य कौशलस्य विकासं भवितुम् अर्हति, किन्तु संवादकौशलस्य वार्तालापस्य एव वृद्धिः भवितुं न अर्हति। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति,
नॉन चॉम्स्की महोदयेन अधलिखितेषु किम् उपदिष्टवान्? यदा शिशु जन्म लभ्यते तदा तस्य भाषायाः प्राथमिकसामर्थ्यं न भवति। अथवा नॉन चॉम्स्की महोदयस्य किं नाम उपदेशमस्ति इति पृच्छति एव। कस्या संस्कृति शिशवः जाताः सन्ति इति आधारेण ते विभिन्नमार्गं भिन्नभिन्नगत्या भाषायाः अधिग्रहणं कुर्वन्ति। एतदपि नास्ति एव, सम्यक् अस्ति एव। सः कस्मिन् संस्कृतिमध्ये जन्म अभवत् तदाधारेण सः भाषां पठिष्यति, एतदपि अशुद्धं भवति। भाषायाः अधिग्रहणं कर्तुं मानवस्य नैषिध्यं सामर्थ्यम् अस्ति। एतत् सम्यक् अस्ति एव। भाषां पठितुं बालस्य मनुष्यस्य नैसर्गिकसामर्थ्यम् अस्ति एव। यत्रापि बालस्य जन्म अभवत् तं नीत्वा कुत्रापि स्थापयतु। कश्चन बालः भारते जन्म लाभं कृतवान्, तं नीत्वा जर्मनी प्रदेशे चीनाप्रदेशे स्थापयतु, सः ततः एव तां भाषाम् अधिगन्तुम् अथवा पठितुं सः शक्नोति एव। एतदेव नॉन चॉम्स्की महोदयस्य एव उपदेशम् आसीत् एव। गुणात्मकपुनर्वलनम् उत्पादरूपेण बालाः भाषायाः अधिगमं कुर्वन्ति, एतदपि अशुद्धम् अस्ति। सम्यक् अस्ति चेत् तृतीयविकल्पः एव शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। बालकानां नवशब्दानाम् अर्थं ज्ञातुं प्रेरणां न दत्त्वा सन्दर्भानुसारं नवीनशब्दानां व्याख्यानं करणीयं वा इति प्रश्नं करोति एव। अथवा करणेन किं लाभः, कः लाभः अस्ति? बालकानां नवशब्दानाम् अर्थं ज्ञातुं प्रेरणा न दत्त्वा सन्दर्भानुसारं नवीनशब्दानां व्याख्यानं करणेन कः लाभः भवति? प्रायः बालकान् भ्रमितान् करोति। यदि वयं किं कुर्मः, नूतनशब्दानाम् अर्थं ज्ञातुं प्रेरणां न दत्त्वा सन्दर्भानुसारं नवीनशब्दानां व्याख्यां कुर्मः, अनेन किं छात्रस्य लाभः भवति? प्रायः बालकान् भ्रमितान् करोति। बालकाः कन्फ्यूस् भवन्ति वा? न। शब्दस्य सृष्टुवदने सहायतां करोति वा? सत्यमस्ति एव। यदि एकः विषयः अस्ति, एकः शब्दः अस्ति, कष्टशब्दः अम्बु इति अस्ति, अम्बु इति शब्दस्य व्याख्यां वयं कुर्मः, अम्बु इति शब्दं कथम् अभवत् इति। तद् लाभदायकं भवति वा कष्टदायकं भवति? कण्ठस्थीकरणे सहायतां करोति। अत्र कण्ठस्थीकरणस्य आवश्यकता एव नास्ति, समयनिरर्थकं भवति, एतदपि शुद्धम् अस्ति। सम्यक् अस्ति, शब्दस्य सृष्टुबोधने सहायतां भवति। यत् आगच्छति तस्य शब्दस्य सृष्टु अर्थबोधनम् एव भवति एव। एतत् शब्दः अस्ति अधिगमः इति। अधिगम इति शब्दस्य वयं व्याख्यां कुर्मः। अधिगमशब्दस्य अधि उपसर्गः अस्ति, गम धातुः अस्ति। गम इत्युक्ते गमनं भवति, अधिक्ते अधिग्रहणं भवति, ज्ञानम् आगच्छति एव। एतत् व्याख्यां कुर्मः चेत् छात्राणां किं भवति, शब्दस्य स्पष्टताम् एव आगच्छति एव। परवर्ती प्रश्नं प्रति गच्छामः। 16 प्रश्नः अस्ति। निम्नलिखितलेखनकार्यं किं कथ्यते? मन्यतां यत् त्वं कथायां वाचको असि आत्मनः मित्रम् एकं पत्रं लिख, यस्मिन् तद् दिवसस्य स्व अनुभवं वर्णयात्। एतत् कीदृशमस्ति? एतत् तु बहु अत्यन्तं सरलः प्रश्नः अस्ति एव। अत्र किं वदति? मन्यता चिन्तयन्तु यत् त्वं कथायां वाचकः अस्ति। एकः कथायाः भवान् किम् अस्ति? वाचकः अस्ति। आत्मनः मित्रम् एकं पत्रं लिख, स्वस्य मित्रस्य कृते एकं पत्रं लिखतु, यस्मिन् तद् दिवसस्य स्व अनुभवं वर्णयत्। यत्र स्वदिनस्य एव तद् किं भवेत्, तत्र सम्पूर्णवर्णनं भवेत् एव। रचनात्मकलेखनं वा, पत्रलेखनं वा, बहिर्वेषणलेखनं वा, दीर्घोत्तरमूलकलेखनं वा। अत्र पश्यामः चेत् पश्यन्तु, अत्र रचना तु नास्ति एव। रचना भवति चेत् ग्रीष्म ऋतुः एतत् सर्वमेव भवति एव, अतः रचना मध्ये न आगच्छति। पत्रलेखनं, पत्रम् इत्युक्ते पत्रमे प्रकारद्वयं भवति। तत्र आवेदन इत्यादि पत्रं भवति, अन्यमेकं पत्रं भवति एव स्वस्य कुशलमङ्गलवार्तासम्पर्के पत्रमेव। अत्र एतदपि न भवति एव। दीर्घ उत्तरलेखनम्, एतदपि दीर्घस्य उत्तरस्य अपि लेखनमपि अत्र न चलति। किं भवति? बहिर्वेषणलेखनीयम्। अत्र अनेन वयं किं कुर्मः, छात्रस्य किं चिन्तयेत् तद्दिवसस्य विषये, तदेव अत्र बहिर्वेषणलेखनम् इत्युक्ते स्वस्य मनसि सः यत् चिन्तयति तदेव अत्र उल्लिखितं करोति एव। आधारभूत अन्तर्व्यक्ति सम्प्रेषणं कथ्यते। कम्युनिकेटिव् स्किल् इत्युक्ते किं कथ्यते, अत्र प्रश्नं करोति एव। अथवा माध्यमः कः अस्ति? उच्चमश्रेण्याः भाषायोग्यता। कम्युनिकेटिव् इत्युक्ते कम्युनिकेटिव् इङ्ग्लिश् भवति, व्यावहारिकभाषा भवति, तेन कः लाभः भवति? उच्चश्रेण्यभाषाप्रयोगः भवति वा? तत्र न। सूक्ष्मीकरणस्य भाषा भवति वा? न। दैनन्दिनस्य वार्तालापस्य भाषा भवति वा? अथवा अन्तर्भाषा भवति? पश्यामः चेत् तत्र समीचीनं विकल्पं भवति, दैनिकवार्तालापस्य भाषा भवति। कम्युनिकेटिव् यदा कुर्मः, आधारभूत अन्तर्व्यक्तिसम्प्रेषणम् इत्युक्ते अहं गत्वा मित्रैः साकं यदा वार्तालापं करोमि तस्मिन् समये भाषा का भवति? दैनिकवार्तालापस्य भाषा।
यद् स्वस्य नगरे या भाषा प्रचलिता अस्ति तस्याः भाषायाः प्रयोगो भवति एव। अतः उच्चश्रेण्य उच्चकोटिरभाषा कदा भवति, यदि ज्येष्ठजन अस्ति तेन साकं भवति। सूक्ष्मीकरणस्य भाषा यदि मत् कश्चन नीचः अस्ति तेन साकं यदा वार्तालापः, लघु लघु शिशवः भवन्ति तैः साकं यदा वार्तालापः तदा भवति एव। सम्यक् विकल्पः दैनिकवार्तालापस्य भाषा इति। परवर्ती प्रश्नं प्रति गच्छामः। लघुकथाश्रवणकाले निम्नलिखितेषु कथमं कार्यं पठनकाले क्रियां कथयितुं शक्यते? छात्राः कथायां घटनाक्रमम् अनुमातुं परस्परं विमर्शं कुर्वन्ति। छात्रेषु जुग्मेषु कार्यं कुर्वन्ति, परस्परं च पठन्ति। छात्राः कवेः जीवनवृत्तस्य विमर्शं कुर्वन्ति। अध्यापकः नवीनशब्दानाम् अर्थं पृच्छति। अत्र प्रश्नम् एकवारं पुनश्च अवगच्छन्तु। लघुकथाश्रवणकाले, लघुकथा तस्य श्रवणसमये निम्नलिखितेषु कथमकार्यं क्रियां कथयितुं शक्यते? अत्र सम्यक् विकल्पः पश्यामः चेत् छात्राः कथायां घटनाक्रमः अनुमातुं परस्परं विमर्शं कुर्वन्ति। छात्राः यदि तस्मिन् समये किं कुर्वन्ति, वार्तालापं कृत्वा आवयोः मध्ये एव चर्चां कृत्वा अनुमानं कृत्वा, घटनायाः अनुमानं कृत्वा परस्परं विमर्शं कर्तुं शक्यते एव। निम्नलिखितेषु कथमः काव्यशास्त्रीयविषयः नास्ति? काव्यशास्त्रस्य विषयः नास्ति इति कः इति प्रश्नं करोति एव। उपमा, चरित्रचित्रणम्, आकृति, रूपकम्। पश्यामः चेत् अत्र समीचीनविकल्पः भवति अन्तिमविकल्पः रूपकम् इति। अन्तिमप्रश्नः एव तदेव अस्ति। पुनः एकवारं तृतीयकक्षायाः विद्यार्थिनाम् अभ्यासपुस्तिका अवलोकनक्रमः भाषाशिक्षकेन काश्चन त्रुटयः चिह्निताः अनुभूयन्ते। एतत् प्रश्नमपि विगतसत्रे आसीत्, अतः एतस्मिन् विषये अधिकं चर्चां न करोमि। अत्र सम्यक् विकल्पः भवति शिशूनां त्रुटयः स्वाभाविकः अस्ति, अतः तस्मिन् विषये अधिकम् अस्माकं न चिन्तनीयं। तेषाम् अवलोकनस्तरम् एव दृष्ट्वा एव अस्माकं तेषां कृते किं करणीयं, मूल्याङ्कनं करणीयम्, अथवा तेषाम् अशुद्धतानाम् अपि संशोधनं करणीयं। ते कस्मिन् स्तरे सन्ति एतदेव अस्माकं प्रारम्भिकसमये द्रष्टव्यमेव। शिशूनां त्रुटयः तु स्वाभाविकः अस्ति, सर्वे त्रुटयः कुर्वन्ति, अतः अवलोकनस्य द्योतकाः सन्ति एतत् चिन्तयित्वा तेषां त्रुटीनां मार्जनं करणीयमेव। मित्राणि, एतद् अद्यतनसत्रम् आसीत्, यत्र वयं केचन प्रश्नानां विषये एव चर्चां कृतवन्तः। पुनः आगामिसत्रे मिलामः, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः।